ओन्नमो भगवते वासुदेवाय। मैत्रेय उवाच जनेषु प्रगृह्णत्स्वेवं पृथुं पृथुलविक्रमम् तत्रोपजग्मुर्मुनयश्चत्वारः सूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजा व्योम्नोऽवतरतोऽर्चिषा लोकानपापान् कुर्वत्यासानुगोचष्टलक्षितान् तद्दर्शनोद्गतान् प्राणान् प्रत्यादित्सुरिवोत्थितः ससदस्यानुगो वैन्य इन्द्रियेशो गुणानि वा गौरवाद्यन्त्रितः सभ्यप्रश्रयानतकन्धरः विधिवत्पूजयाञ्चक्रे गृहीताध्यर्हणासनान् तत्पादशौचसलिलैर्मार्जितालकबन्धनः तत्र शीलवतां वृत्तमाचरन्मानयन्निव हाटकासन आसीनान् स्वधिष्ण्येष्विव पावकान् श्रद्धासंयमसंयुक्तः प्रीतः प्राह भवाग्रजान् पृथुरुवाच अहो आचरितं किं मे मङ्गलं मङ्गलायनाः यस्य वो दर्शनं ह्यासीद्दुर्दर्शानाञ्च योगिभिः किं तस्य दुर्लभतरमिह लोके परत्र च यस्य विप्राः प्रसीदन्ति शिवो विष्णुश्च सानुगः नैव लक्षयते लोको लोकान् पर्यटतोऽपि यान् यथा सर्वदृशं सर्व आत्मानं येऽस्य हेतवः अधना अपि ते धन्याः साधवो गृहमेधिनः यद्गृहाह्यर्हवर्याम्बतृणभूमीश्वरावराः व्यालालयद्रुमा वैतेऽप्यरिक्ताखिलसम्पदः यद्गृहास्तीर्थपादीयपादतीर्थविवर्जिताः स्वागतं वो द्विजश्रेष्ठा यद्व्रतानि मुमुक्षवः चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्नः कुशलन्नाथा इन्द्रियार्थार्थवेदिनां व्यसनावाप एतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामेषु नेष्यते कुशला यत्र न सन्ति मतिवृत्तयः तदहं कृतविश्रम्भः सुहृदोऽवस्तपस्विनां सम्पृच्छे भवयेतस्मिन् क्षेमः केनाञ्जसा भवेत् व्यक्तमात्मवतामात्मा भगवानात्मभावनः स्वानामनुग्रहाये मां सिद्धरूपी चरत्यजः मैत्रेय उवाच पृथोस्तत्सूक्तमाकर्ण्यसारं सुष्ठुमितं मधु स्मयमान इव प्रीत्या कुमारः प्रत्युवाचः सनत्कुमार उवाच साधु पृष्टं महाराज सर्वभूतहितात्मना भवता विदुषा चापि साधूनां मतिरीदृशी सङ्गमः खलु साधूनामुभयेषाञ्च सम्मतः यत्सम्भाषणसम्प्रश्नः सर्वेषां वितनोतिशम् अस्त्येव राजन् भवतो मधुद्विषपादारविन्दस्य गुणानुवादने रतिर्दुरापा विधुनोति नैष्ठिकी कामं कषायं मलमन्तरात्मनः शास्त्रेष्वियानेव सुनिश्चितो नृणां क्षेमस्य सध्यग्विमृशेषु हेतुः असङ्ग आत्मव्यतिरिक्त आत्मनि दृढा रतिर्ब्रह्मणि निर्गुणे च या सा श्रद्धया भगवद्धर्मचर्यया जिज्ञासयाध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवः कथया पुण्यया च अर्थेन्द्रियारामसगोष्ठ्यतृष्णया तत्सम्मतानामपरिग्रहेण च विविक्तरुच्या परितोष आत्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंस्यचर्यया स्मृत्या मुकुन्दाचरिताग्र्यसीधुना यमैरकामैर्नियमैश्चाप्यनिन्दया निरीहया द्वन्द्वतितिक्षया च हरेर्मुहुस्तत्परकर्णपूरगुणाभिधानेन विजृम्भमाणया भक्त्या ह्यसङ्गः सदसत्यनात्मनि स्यान्निर्गुणे ब्रह्मणि चाञ्जसा रतिः
यदा रतिर्ब्रह्मणि नैष्ठिकी पुमानाचार्यवान् ज्ञानविरागरंहसा दहत्यवीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिवोत्थितोऽग्निः दग्धाशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यद्व्यवधानं पुरस्तात् स्वप्ने यथा पुरुषस्तद्विनाशे आत्मानमिन्द्रियार्थं च परं यदुभयोरपि सत्याशय उपाधौ वै पुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जलादावपि पूरुषः आत्मनश्च परस्यापि भिदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टैराक्षिप्तं ध्यायतां मनः चेतनां हरते बुद्धेस्तम्भस्तोऽयमिव हृदात् भ्रश्यत्यनुस्मृतिश्चित्तं ज्ञानभ्रंशस्मृतिक्षये तद्रोधं कवयः प्राहुरात्मापन्नवमात्मनः नातः परतरो लोके पुंसस्वार्थव्यतिक्रमः यदध्यन्यस्य प्रेयस्त्वमात्मनः स्वव्यतिक्रमात् अर्थेन्द्रियार्थाभिध्यानं सर्वार्थापन्नवो नृणां भ्रंशितो ज्ञानविज्ञानाद्येनाविशति मुख्यताम् न कुर्यात् कर्हिचित् सङ्गं तमस्तीव्रन्ति तीरिषुः धर्मार्थकाममोक्षाणां यदत्यन्तविघातकम् तत्रापि मोक्ष एवार्थ आत्यन्तिकतयेष्यते त्रैवर्ग्योऽर्थो यतो नित्यं कृतान्तभयसंयुतः परे वरे च ये भावा गुणव्यतिकरादनो न तेषां विद्यते क्षेममीशविध्वंसिताशिषाम् तत्त्वन्नरेन्द्रजगतामथ तस्थुषां च देहेन्द्रियासु धिषणात्मभिरावृतानाम् यः क्षेत्रवित्तपतया हृदि विश्वगाविः प्रत्यक्षकास्ति भगवांस्तमवेहि सोऽस्मि यस्मिन्निदं सदसदात्मतया विभाति माया विवेकविधुतिस्रजिवा हि बुद्धिः तं नित्यमुक्तपरिशुद्धविबुद्धतत्त्वं प्रत्यूढकर्मकलिलप्रकृतिं प्रपद्ये यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितमुद्ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपि रुद्धस्रोतो गणास्तमरणं भज वासुदेवम् कृच्छ्रो महानिह भवार्णवमप्लवेषां षड्वर्गनक्रमसुखेन तितीरशन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्घ्रिं कृत्वोडुपं व्यसनमुत्तरदुस्तरार्णम् मैत्रेय उवाच स एवं ब्रह्मपुत्रेण कुमारेण आत्ममेधसा दर्शितात्मगतिः सम्यक् प्रशस्योवाच तन्नृपः राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्तानुकम्पिना तमापादयितुं ब्रह्मन् भगवन् यूयमागताः निष्पादितश्च कार्ष्ण्येन भगवद्भिर्घृणालुभिः साधूच्छिष्टं हि मे सर्वमात्मना सह किन्ददे प्राणादाराः सुता ब्रह्मन् गृहाश्च सपरिच्छदाः राज्यं बलं महीकोश इति सर्वं निवेदितम् सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं ददाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्त्वदभ्रकरुणाः स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रम् मैत्रेय उवाच त आत्मयोगपतय आदिराजेन पूजिताः शीलं तदीयं शंसन्तः खे भुवन्मिषतान्नृणाम् वैन्यस्तु धुर्यो महतां संस्थित्याध्यात्मशिक्षया
आप्तकाममिवात्मानं मेन आत्मन्यवस्थितः कर्माणि च यथा कालं यथा देशं यथा बलं यथोचितं यथा वित्तमकरोद्ब्रह्मसात्कृतम् फलं ब्रह्मणि विन्यस्य निर्विषङ्गः समाहितः कर्माध्यक्षं च मन्नान आत्मानं प्रकृतेः परम् गृहेषु वर्तमानोऽपि स साम्राज्यश्रियान्वितः नासज्जतेन्द्रियार्थेषु निरहं मतिरर्कवत् एवमध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पञ्चार्चिष्यात्मसम्मतान् विजिताश्वं धूम्रकेशं हर्यश्वं द्रविणं वृकं सर्वेषां लोकपालानां दधारैकः पृथुर्गुणान् गोपीठाय जगत्सृष्टेः काले स्वे स्वेच्युतात्मकः मनोवाग्वृत्तिभिः सौम्यैर्गुणैः संरञ्जयन् प्रजाः राजेत्यथान्नामधेयं सोमराज इवापरः सूर्यवद्विसृजन् गृह्णन् प्रतपंश्च भुवो वसु दुर्धर्षस्तेजसेवाग्निर्महेन्द्र इव दुर्जयः तितिक्षया धरित्रीवद्यौरिवाभीष्टदो नृणाम् वर्षति स्म यथा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मराडिव शिक्षायामाश्चर्ये हिमवानिव कुबेर इव कोशाढ्यो गुप्तार्थो वरुणो यथा मातरिष्वेव सर्वात्मा बलेन सह सौजसा अविषह्यतया देवो भगवान् भूतराडिव कन्दर्प इव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुवन्द्रेणां प्रभुत्वे भगवानजः बृहस्पतिर्ब्रह्मवादे आत्मवत्त्वे स्वयं हरिः भक्त्या गोगुरुविप्रेषु विश्वक्सेनानुवर्तिषु ह्रिया प्रसृजशीलाभ्यामात्मतुल्यः परोद्यमे कीर्त्योर्ध्वगीतया पुंभिस्त्रैलोक्ये तत्र तत्रः प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सतामिव इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते 12 सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।